युधस्तोत्रं प्रारम्भः स्फुरत् सहस्ररशिखाति तीव्रं सुदर्शनं भास्करकोर्णितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्थानिलपूरितस्य यस्य त्वनिर्धानमदर्पहन्ता रम्भाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिपृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठ छेदच्च रक्षोनिदधिग्रधारम् तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ञानिनादश्रवणात्सुराणां चेदांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिवानवर्षि सार्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेत्योऽनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वनेरणे शत्रुजलाग्निमध्ये यदृच्छयावत्सु महाभयेषु इदं पठं स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृत सर्वरक्षः सशङ्खचक्रं सकलाधिसाङ्गं पीताम्बरं कौस्तु भवत्सचिह्नम् श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पादुकेशवः जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पादुकेशवः अथ पञ्चायुधस्तोत्रं सम्पूर्णम्।